महादणाधिपतये नमः महा। आङ्गिकम्भुवनै यस्य वाचिकम् सर्ववाङ्मयम् चन्द्रतारादि तं वन्दे सात्विकम् शिवम् अथ चरणशृङ्गरहितश्रीनटराजस्तोत्रम् सदञ्चितमुदञ्चित निकुञ्चत पदञ्जल झलञ्चलितमञ्जुकटकम् पतञ्जलि दृगञ्जनमनञ्जनमचञ्चल पदञ्जनभञ्जनकरं कदम्बरुचिमम्बरवशं परममलम् चिदम्बुधि मणिम्बुध हृदम्बुज रविम्पर चिदम्बरनटं हृदि भज परं त्रिपुरभञ्जनमनन्तकृत कङ्कणमखण्डदयमन्तरहितं विरिञ्चि सुरसंहति पुरन्दर विचिन्तितपदन्तरुणचन्द्र मकुटं परं पदविखण्डितयमम् भसितमण्डित तनुं मदन वञ्चन परं चिरन्तनममुं प्रणव सञ्चितनिधिं परचिदम्बरनटं हृदि भज

त्नविलसत्कटक किङ्किणि झलन् झल झलञ्झल रवं मुकुन्द विधिहस्तमद्दलयध्वनिधितनर्तनपदं शपुन्तरथ बर्हिरथ नन्दिमुख शृङ्गिरिटिभृङ्गिगणसङ्घनिकटं सनन्द शनक प्रमुख वन्दितपदं परचिदम्बरनटं हृदि भज अनन्तमहसन् त्रि दशवन्द्यचरणं मुनि हृदन्तर वसन्तमलम् कबन्धविधव हवन्निमखबन्धुर विमञ्जुवपुषम् अनन्त विभवन् त्रिजगदन्तर मणिन्त्रिनयनन् त्रिपुरखण्डन परम् सनन्द मुनि वन्दितपदं सकरुणम् परचिदम्बरनटम् हृदि भज अचिन्त्यमलिवृन्दरुचिबन्धुर न्द निकुरं बधवलं मुकुन्द सुरवृन्दृकृतवन्दनलसन्तमहि कुण्डलधरम् अकम्पमनुकम्पितरतिं सुजन मङ्गलनिधिं गज हरं पशुपतिं प्रणतरञ्जन परं परचिदम्बरनटं हृदि भज परं सुरवरं पुरहरं पशुपतिं जनितदन्ति मुखषण्मुखममुं मृडं कनकपिङ्गलजटं सनकपङ्कजरविं सुमनसं हिमरुचिम् असङ्गमनसञ्जलधिजन्मगरलङ्कवलयन्तमतुलङ्गुणनिधिं सनन्दवरदं शमितमिन्दुवदनं परचिदं वरनटं हृदि भज अजङ्क्षितिरथं रथं भुजगपुङ्गव गुणङ्कनक शृङ्गि धनु शङ्करलसत्कुरङ्ग पृथुटङ्क परशुं रुचिरकुङ्कुमरुचिण्डमरुकञ्चदधतं मुकुन्द विशिखन्नमदवन्ध्यफलदन्निगमवृन्दतु रगन्निरुपमं सचण्डिकममुञ्झटिति संहृत पुरं परचिदम्बरनटं हृदि भज ङ्ग परिपन्थिनमजं क्षितिधुरन्धरमलङ्करुणयन्तमखिलं ज्वलन्तमनलन्दधतमन्तकरिपुं सततमिन्द्र सुरवन्दितपदम् उदञ्चदरविन्द कुलबन्धुशतबिम्बरुचिसंहति सुगन्धि वपुषम् पतञ्जलिनुतं प्रणव पञ्जर शुकं परचिदम्बरनटं हृदि भज

श्री पतंजली चरण चण नटराज नटराजस्तोत समाप्त